प्रथमः प्रश्नः अस्ति मांटेसरी विधे प्रयोगः भवति। जानन्ति एव चिन्तयामि मांटेसरी विधे विषये। मांटेसरी विधे प्रयोगः कुत्र भवति इति प्रश्नं करोति। श्वश्वरवाचने, लेखनशिक्षणे, मौनवाचने, सर्वम् इति प्रश्नं भवति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति मांटेसरी विधे प्रयोगः कुत्र भवति। अत्र सम्यक् उत्तरं भवति लेखनशिक्षणे। मांटेसरी विधे प्रयोगं लेखनशिक्षणे भवति। यदा वयं लेखनकौशलस्य विकासं कुर्मः तस्मिन् काले मांटेसरी विधे प्रयोगं भवति। मांटेसरी विधे नियमानुसारं भवति। तत्र मांटेसरी विधि वदति एव लेखनसमये अस्माकं नेत्रं, हस्तद्वयं, कर्णं, मस्तिष्क एते सर्वे सक्रियाः भवन्ति। अतः लेखनकौशलं सर्वासु कौशलेषु अत्यन्तं महत्त्वपूर्णकौशलं भवति, यतो हि अत्र सर्वेषां कार्यं चलति। अतः लेखनकौशलस्य विकासे मांटेसरी विधे आवश्यकं भवति। परवर्ती प्रश्नं पश्यन्तु, निम्नलिखितेषु व्याकरणं पाठयितुं प्रभावकारी मार्गः कः। इत्युक्ते पाठनाय व्याकरणं, छात्रान् व्याकरणं वयं पाठयितुम् इच्छामः, अतः सर्वोत्तमः मार्गः कः इति प्रश्नं करोति। विकल्पान् पश्यन्तु, आदौ व्याकरणनियमानां पाठनं पश्चात् उदाहरणानां, पुनश्च पाठस्य अनुवादसमये व्याकरणनियमानां पाठनं, एकस्य विशिष्टव्याकरणपुस्तकस्य आधारेण व्याकरणं, सन्दर्भानुसारं व्याकरणपाठनं, येन नियमानाम् आविष्कारः भवेत्। विकल्पान् अवगच्छन्तु, उत्तरं स्वयमेव आगमिष्यति एव। प्रश्नः अस्माकं व्याकरणपाठने अस्ति, अतः व्याकरणपाठने पद्धतिद्वयं प्रचलति। एका पद्धतिः भवति आरोहपद्धतिः, अन्य एका भवति अवरोहपद्धतिः। अवरोहपद्धतिः अपेक्षया आरोहपद्धतिः समीचीनं भवति। किमर्थम् इत्युक्ते अत्र प्रारम्भिकसमये उदाहरणम् आगच्छति। अतः पश्यन्तु इदानीं विकल्पान्, आदौ व्याकरणनियमानां पाठनं पश्चात् उदाहरणानाम्। अत्र अवरोहपद्धत्याः प्रयोगं भवति। अवरोहपद्धत्या इतोपि नामद्वयं वर्तते। एका भवति निगमनपद्धतिः इत्यपि वदन्ति, अमनोवैज्ञानिकपद्धतिः इत्यपि वदन्ति। अतः प्रारम्भिकसमये व्याकरणनियमानां पाठनं एतत्तु अशुद्धं भवति, अत्यन्तं कष्टं भवति एव छात्राणां कृते। पाठस्य अनुवादसमये व्याकरणनियमानां पाठनीयं। ट्रान्स्लेशन् कुर्मः विषयं, तस्मिन् काले एव छात्रान् नियमान् वदामः, एतदपि असम्यक् भवति एव। एकस्य विशिष्टव्याकरणपुस्तकस्य आधारेण व्याकरणपाठनं, किमपि विशिष्टं व्याकरणपुस्तकं स्वीकृत्य छात्रान् व्याकरणं पाठयामः। व्याकरणं पाठनाय पुस्तकस्य आवश्यकता तु अस्ति एव, किन्तु कञ्चित् विशिष्टं पुस्तकं स्वीकृत्य पाठनम् एतदपि सम्यक् न भवति। अतः तृतीयविकल्पः अपि सम्यक् नास्ति। चतुर्थविकल्पे किं भवति? सन्दर्भानुसारं व्याकरणं पाठनं, येन नियमानाम् आविष्कारः भवेत्। सन्दर्भानुगुणं, विषयानुगुणम् एकमेकं विषयं बिन्दुं स्वीकृत्य एव पाठनीयं, येन नियमः स्वयम् आविष्कारः भवति। इत्युक्ते प्रारम्भिकसमये एव उदाहरणानाम् उपस्थापनात् परमेव तत्र नियमं प्रति गन्तव्यम्। इत्युक्ते अस्माकं सन्धिनियमः अस्ति इकुयणाचि इति। इदम् इकुयणाचि इति बिन्दुं पाठयितुम् अहं किं करोमि? साक्षात् इकुयणाचि सूत्रं स्थापयामि, चेत् छात्राणां कृते समस्या भवति। छात्राः किञ्चित् नूतनम् इति चिन्तयन्ति, कन्फ्यूस् भवन्ति। किन्तु तस्मिन् स्थाने अहं किं करोमि? केचन शब्दान् लिखामि, यद्यपि एवं प्रकारेण भिन्नभिन्नशब्दान् लिखामि एव। अनन्तरं तस्य सन्धिं करोतु इति छात्रान् वदामि। अनन्तरं छात्राः सन्धिं कुर्वन्ति। अनन्तरं वदामि अत्र इकारात् परं यदि अन्यस्वरवर्णः आगच्छति उभयो मिलितो य भवति, एतत् सूत्रं भवति इकुयणाचि इति। अनेन छात्राणामपि ज्ञानवर्धनं भवति। अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः, सन्दर्भानुसारं व्याकरणं पाठनं, येन छात्राः स्वयं नियमानाम् आविष्कारः करिष्यन्ति एव। परवर्ती प्रश्नः अस्ति, भाषाशिक्षणस्य महत्त्वपूर्णविशेषता भवेत्। भाषां पाठयामः, भाषापाठनस्य, भाषाशिक्षाप्रदानस्य महत्त्वपूर्णविशेषता का अस्ति? विद्यार्थीनां रुचि, व्याकरणस्य ज्ञानं, शुद्ध उच्चारणं, व्यावहारिकज्ञानं। भाषां वयं जनान्, छात्रान् किमर्थं पाठयामः? मानवः किमर्थं भाषां पठति? प्रश्नः एवं प्रकारेण अस्ति। पश्यामः चेत् अत्र सम्यक् उत्तरं भवति व्यावहारिकज्ञानं। समाजे यस्य भाषा, यस्य व्यवहारः यादृशी भवति, सः समाजे तथा सम्मानं प्राप्नोति। अतः अस्माकं भाषाशिक्षणम् अथवा भाषापाठनस्य मुख्यं लक्ष्यं भवति व्यावहारिकज्ञानप्रदानम् इति। सम्यक् विकल्पः अत्र व्यावहारिकज्ञानम् इति भवति एव। परवर्ती प्रश्नं पश्यन्तु, चतुर्थप्रश्नः अस्ति, सामाजिकविनिमयः इत्युक्ते सोशियल् इण्टरियाक्षन् इति सिद्धान्तः केन सम्बन्धः? पाणिनेः, स्किन्नर्, बायोगोस्की, कोल्वर्क्।
प्रायः जानन्ति एव एतस्य उत्तरं समीचीनं किं भवति, यतो हि पाणिनेः व्याकरणस्य कृते अवधानं भवति, अतः सम्यक् उत्तरम् अत्र भवति बायगोस्की इति। तथैव कोल्बर्ग् महोदयस्य नैतिकविकाससम्पर्के एव सिद्धान्तं भवति। अत्र बायगोस्की महोदयस्य कथनस्य अभिप्रायः भवति, एकः बालः समाजात् अधिकं शिक्षां प्राप्तुम् अर्हति पुस्तकपठनं इत्यादि अपेक्षया, यदि सः समाजे सम्यक् रूपेण चलति इत्यस्य परिवेशः सम्यक् अस्ति चेत् तस्य भाषाज्ञानम् अपि वृद्धिः भवति, एवं तस्य मतं वर्तते एव। सम्प्रति अग्रे पश्यामः, एव परवर्तिप्रश्नः अस्ति। व्याकरणस्य प्रमुखं कार्यम् अस्ति समाजस्य स्थापना, धर्मस्य प्रधानता, भाषायाः विश्लेषणम्, अर्थसंश्लेषणम्, अर्थस्य संश्लेषणं। समीचीनं विकल्पं ये जानन्ति ते वक्तुम् अर्हन्ति एव। व्याकरणपठनस्य अथवा व्याकरणशिक्षादानस्य अस्माकं मुख्यं कार्यं किं भवति यदि पश्यामः चेत्, अत्र समुचितविकल्पः भवति भाषायाः विश्लेषणं। भाषायाः विश्लेषणार्थमेव अस्माकं व्याकरणकार्यं चलति। विश्लेषणम् इत्युक्ते तत्र कुत्र सन्धिः भवति, कुत्र समासः भवति, कुत्र प्रत्ययस्य प्रयोगं भवति, एतेषु विषयेषु तत्र विश्लेषणम् एव भवति एव। अतः व्याकरणस्य प्रमुखकार्यम् अस्ति भाषायाः विश्लेषणं करणीयम् इति। सम्यक् विकल्पः अत्र भवति सी विकल्पः, भाषायाः विश्लेषणं इति। परवर्तिप्रश्नं पश्यन्तु, अधोलिखितेषु किं बालानां भाषायाः अधिग्रहणे अधिकं सहायकं भवेत्, एवं प्रश्नमस्ति। भाषायाः अधिग्रहणसम्पर्के अधिग्रहण अधिगम नाम अधिगम पुनश्च अधिग्रहणम्, एतयोः मध्ये कः प्रभेदः अहं पूर्वमेव वीडियो मध्ये उक्तवान् एव। भाषा अर्जन भाषा अधिग्रहम भाषा अर्जन भाषा अधिगम मध्ये कः प्रभेदः, एतेषु विषयेषु पूर्वमेव अस्माकं चर्चा जाता एव, तद् वीडियो द्रष्टुम् अर्हन्ति एव। अधोलिखितेषु किं बालानां भाषायाः अधिग्रहणे अधिकं सहायकं भवेत्, गृहस्य वातावरणे यत्र अधिकं भाषितुं बालायाः अनुमतिः न दीयते, गृहपरिसरे च ज्येष्ठानां वार्तालापस्य श्रवणं केवलं, शुद्धानाम् उच्चारितशब्दानां वाक्यानां वा पुनः पुनः अभ्यासं कर्तुं बालेभ्यः निर्देशः, अन्यबालैः सह क्रीडा। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। एकस्य बालस्य कथम् एकस्य शिशुः अथवा एकस्य बालस्य कथं भाषा अधिग्रहणं भवति, भाषा कथं सः ग्रहणं करोति, स्वीकरोति भाषां, पश्यन्तु। प्रथमं विकल्पः तु न भविष्यति एव। यदि गृहस्य वातावरणम् अधिकं भाषितुं यदि बालान् यदि अनुमतिं न दद्मः तेनापि न लाभः भवति, अतः तेषां कृते वयं वदामः भाषाम् अधिकं पठतु, भाषां शृणोतु, अतः वदामः चेत् तस्य विकासः भवति। अतः वातावरणं तथैव भवेत् अस्माकं, येन छात्राः अधिकं भाषितुं शक्नुवन्ति, अधिकं वक्तुं शक्नुवन्ति, पुनश्च श्रोतुमपि शक्नुवन्ति। तत्र तेषां कृते अनुमतिं वयं न दद्मः तेन लाभः न भवति। गृहपरिसरे ज्येष्ठानां वार्तालापस्य श्रवणं, केवलं श्रवणेन अपि भाषाग्रहणं कदापि न भवति, व्यवहारे न आगच्छति, अतः अयं विकल्पः अपि न भवति। शुद्धानाम् उच्चारितशब्दानां वाक्यानां वा पुनः पुनः अभ्यासं कर्तुं बालेभ्यः निर्देशः, निर्देश भाषाशिक्षाग्रहणे कदापि निर्देशस्य आवश्यकता न भवति, अतः अयं विकल्पः अपि अशुद्धं भवति। अन्ये बालैः सह क्रीडा, अतः सम्यक् विकल्पः अत्र भवति अन्ये बालैः सह क्रीडा। यदि अन्यछात्रैः सह यदि वयं किं कुर्मः वार्तालापं कुर्मः अथवा तान् प्रेरयामः भवान् तत्र गत्वा अन्यबालैः सह क्रीडतु, तत्र किं भवति समवयस्कः भवन्ति च बालः, अतः तत्र भाषा आदानप्रदानं भवति, भाषाविकासछात्राणाम् अधिकं भवति एव। अग्रे पश्यामः परवर्तिप्रश्नं पश्यन्तु, संस्कृतभाषायाः प्राणतत्त्वम् अस्ति, भाषायाः प्राणतत्त्वं क भवति, प्रत्येकभाषायाः प्राणतत्त्वम् एकमेव भवति, तद्भवति व्याकरणम् एव। व्याकरणस्यैव अंशः भवति एव अनुवादसन्धिसमासः एव। प्रत्येकभाषायाः एवमपि कदाचित् प्रश्नः भवितुम् अर्हति भाषायाः प्राणतत्त्वं कः अस्ति इति, तत्र समुचितविकल्पः भवति व्याकरणम् इति। परवर्तिप्रश्नं पश्यन्तु, अष्टमप्रश्नः अस्ति, बालाः सहजतया भाषायाः अधिग्रहणं कुर्वन्ति, यदि बालाः एकस्मिन् काले एकया एव भाषायाः परिचिताः भवन्ति, अनेकाभिः भाषाभिः परिचिताः भवन्ति, यासाम् उपस्थितिः तेषाम् अव्यभिहिते वातावरणे अस्ति, एकान्तेन इलेक्ट्रानिक् माध्यमेन मुद्रितप्रसारणमाध्यमेन च परिवेष्टितः भवन्ति, तस्य भाषायाः व्याकरणसंरचनाभिः सह परिचिताः भवन्ति। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। बालाः सहजतया भाषा अधिग्रहणं कुर्वन्ति यदि ते बालाः अनेकाभिः भाषाभिः सह परिचिताः भवन्ति, नाम बहुभाषाभिः यदि ते परिचिताः भविष्यन्ति चेत् तेषां किं भवति नाम बहु लाभः भवति, ते इतोपि भाषां पठितुं
शक्नुवन्ति, इतोपि नूतनं विषयं ज्ञातुमपि शक्नुवन्ति। यथा पश्यन्तु कुत्रचित् वर्गः भवति इत्युक्ते ट्रेनिङ्ग् केम्प् भवति। अतः अत्र वर्गे पश्यन्तु तत्र विविधक्षेत्रेषु बालाः आगच्छन्ति, जनाः आगच्छन्ति, इत्युक्ते केम्प् मध्ये अपि वक्तुं शक्नुमः एव। तत्र जनाः तेषाम् अनुपस्थितिसमये एव ते न जानन्ति ते किं वदन्ति, तथापि एकमेकं लघुवाक्यमपि वक्तुं शक्नुवन्ति। तस्य कारणं किं भवति, विभिन्नक्षेत्रस्य जनाः आगच्छन्ति, ते तत्र तया भाषा एव व्यवहारं कुर्वन्ति, येन तेषां सन्ने सन्ने एव अन्यभाषाणां व्यवहारः अपि ते प्राप्नुवन्ति। अतः सम्यक् विकल्पः भवति, अनेकाभिः भाषाभिः परिचिताः तदा भवन्ति यासाम् उपस्थितिः तेषाम् अव्यवहिते वातावरणे अस्ति। परवर्तिप्रश्नं पश्यन्तु, संस्कृतशिक्षणस्य प्रमुखा समस्या, अस्माकं संस्कृतशिक्षणे एका समस्या अस्ति, समस्या अस्ति इत्युक्ते पूर्वम् आसीत्, इदानीं सा समस्या न दृश्यते एव। दोषपूर्णशिक्षापद्धति, अशिक्षा संसाधनानाम् अभावः, भेदभावपूर्णशिक्षणं। यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति दोषपूर्णशिक्षणपद्धति अथवा शिक्षापद्धति, अस्माकं दोषपूर्णशिक्षापद्धति यदि वयम् आचरामः तर्हि कदापि अस्माकं लाभः न भविष्यति। यथा विद्यालयेषु किमर्थं तत्र वदन्ति लेसन् प्लान् निर्माणं कुर्वन्तु, लेसन् प्लान् मध्ये सम्यक् रूपेण अस्माकं शिक्षापद्धतिः भवति, कदा नाम प्रारम्भिकसमये किं करणीयं, तदुपरान्त किं करणीयम्, एतत् सर्वं तत्र लिखितरूपेण भवति एव। किन्तु अतः अस्माकं शिक्षणपद्धतिः किं भवति, सम्यक् रूपेण प्रचलति। किन्तु यदि यत्किमपि पाठयामः गत्वा विद्यालये तर्हि तत्र लाभः न भवति। अतः संस्कृतशिक्षणस्य प्रमुखा समस्या भवति दोषपूर्णशिक्षणपद्धतिः एव। यदि सम्यक् रूपेण पाठनाय आवश्यकता अस्ति तर्हि लेसन् प्लान् निर्माणनीयं, पुनश्च पञ्चपद्धतीनामपि व्यवहारं करणीयं, येन अस्माकं शिक्षणपद्धतिः सम्यक् भविष्यति। परवर्तिप्रश्नं पश्यन्तु, एकस्य पाठस्य पठनविषये अधोलिखितेषु किं सर्वाधिकं महत्त्वपूर्णं, एकं विषयं भवन्तः पाठयितुम् इच्छन्ति अतः तदर्थम् अधोलिखितेषु सर्वाधिकमहत्त्वपूर्णं किम् अस्ति, पाठस्य प्रत्येकं शब्दस्य पठनं, विरामचिह्नानाम् उपरि ध्यानं, लिखितपाठस्य अर्थप्राप्ति, सुच्चारणसहितं पाठस्य उच्चैः पठनं। प्रश्नमेकवारं पुनश्च अवगच्छन्तु, एकस्य पाठस्य पठनसमये पठनविषये अधोलिखितेषु किं सर्वाधिकं महत्त्वपूर्णम्, एकं पाठं यदा वयं पठामः तस्मिन् समये अस्माकं मुख्यं लक्ष्यं किं भवेत् एव पश्यामः चेत् अत्र समुचितविकल्पः भवति लिखितपाठस्य अर्थप्राप्तिः। यत् विषयं वयं पठामः, यं पाठं वयं पठामः, यदा तत् पाठं पठामः तस्मिन् काले यदि तस्य अर्थमेव अवगमनं न भवति, अर्थमेव यदि वयं न जानीमः तर्हि तस्य पाठस्य पठनस्य आवश्यकता एव न भवति। अतः मुख्यमत्र भवति एकस्य पाठस्य पठनसमये अस्माकं तत्र ध्यानं भवेत्, लिखितपाठस्य अर्थप्राप्तिः, यथा प्रत्येकबिन्दुः अर्थं वयं जानीमः तदर्थम् अस्माकं प्रयासः सर्वदा स्यात् एव। लिखितपाठस्य अर्थप्राप्तिः एव सम्यक् उत्तरम् अत्र भवति। यथा इदानीं भवन्तः पश्यन्तु रघुवंशम् इति विषयं वयं दद्मः एव कस्यचित् व्यालस्य कृते, सः किं करोति सम्यक् रूपेण उच्चारणं कृत्वा पठति किन्तु तस्य अर्थं न जानाति, तर्हि पठनस्य लाभः एव नास्ति। अतः लाभः कदा भवति, प्रत्येक यत्किमपि तत्र लिखितमस्ति प्रत्येकलिखित अक्षरस्य यदि अर्थं ज्ञात्वा यदि पठामः तर्हि अस्माकं पठनस्य लाभः भवति एव। परवर्तिप्रश्नं पश्यन्तु, कण्ठस्थीकरणस्य आवश्यकम् अस्ति, कस्मिन् स्थाने कण्ठस्थीकरणस्य आवश्यकता भवति, नाट्यशिक्षणे, कथाशिक्षणे, व्याकरणशिक्षणे, गद्यशिक्षणे। संस्कृतक्षेत्रे यदि पश्यामः चेत् अधिकाधिकपद्यशिक्षणम् अथवा सुभाषितानां कण्ठस्थीकरणस्य आवश्यकं भवति, अन्यथा व्याकरणं यदा पठामः अथवा व्याकरणं यदा वयं पाठयामः तस्मिन् काले व्याकरणसूत्राणाम् अभ्यासाय एव कण्ठस्थीकरणस्य आवश्यकता भवति। अतः अत्र समुचितविकल्पः भवति व्याकरणशिक्षणे, यतो व्याकरणं यदा पाठयामः तदा सूत्राणि आगच्छन्ति, नियमः आगच्छति, अतः एतेषामेव रटनं करणीयम्। अन्य यथा नाट्यशिक्षणे डैलाग् भवति अतः तत् डैलाग् वयं रटितुं शक्नुमः एव, रटनस्य आवश्यकता नास्ति, स्मृत्वा अपि अन्यभिन्नरूपेण अपि वक्तुं शक्नुमः। कथाशिक्षणमपि तथैव, कथा अस्ति अतः तस्य सारांशं केवलं वक्तव्यं, गद्ये अपि तथैव, अतः समुचितविकल्पः अत्र भवति व्याकरणशिक्षणे इति। परवर्तिप्रश्नः अस्ति, अधस्तनेषु किं भाषायाः अध्यापनस्य उद्देश्यं नास्ति, अधोलिखितेषु भाषा अध्यापनस्य उद्देश्यं नास्ति किमेव, अर्थ अवबोधसहितं पठने क्षमतावृद्धिः, अत्र पठने इति अभवत् एव,
अर्थ अवबोध सहित पठने क्षमता वृद्धि आयासपूर्व विचारण अभिव्यक्ति आयासपूर्ण स्वेच्छया यत्किमपि मनसि आगच्छति तद् शुद्धवाक्यं भवतु अशुद्धवाक्यं भवतु कदाचित् कटुवाक्यं भवतु यत्किमपि मनसि आगच्छति तस्य व्यवहार अथवा तस्य विकेन्द्रीकरणं वक्तव्यं तथैव अभिव्यक्तिकरणं श्रुतस्य अवबोधने क्षमता बुद्धि सुसंगत लेखनस्य विकासः समुचितम् उत्तरं जे जानन्ति वक्तुम् अर्हन्ति एव नाम भाषा अध्यापनस्य उद्देश्यम् अस्माकं किम् अस्ति अत्र यदि पश्यामः चेत् अत्र समुचित विकल्पः भवति किं नास्ति क्षम्यतां भाषा अध्यापनस्य अस्माकम् उद्देश्यं किं नास्ति समुचित विकल्पः अत्र द्वितीय विकल्पः एव भवति इत्युक्ते आयासपूर्व विचारणम् अभिव्यक्ति स्वच्छया मनसि यत्किमपि आगच्छति यदि तद् उपस्थापयामि यस्य कस्यापि पुरतः तर्हि तत्र समस्या भवति अतः सर्वदा कथनकाले किञ्चित् ध्यानेन स वक्तव्यं येन लाभः भवति एव मनसि यत्किमपि आगच्छति कटुवाक्यमेव वदामः अशुद्धशब्दानपि प्रयोगं कुर्मः चेत् तत्र हानिः भवति अतः अस्माकं ध्यानं भवेत् यदा कदापि वदामः सम्यक् वाक्यं वदामः एव परवर्ति प्रश्नं पश्यन्तु भाषा प्रयोजनम् अस्ति भाषा किमर्थम् आवश्यकं प्रयोजनम् इत्युक्ते आवश्यकं भाषा प्रयोजनम् अवग्रहणाय विज्ञान अभिवर्धनं व्यवहारज्ञानसम्पादनम् उपरोक्त सर्वं मित्राणि पश्यन्तु अत्र बहु अत्यन्तसरलः प्रश्नः अस्ति अत्र समुचितविकल्पः भवति उपरोक्तसर्वं भावग्रहणाय भाषा नित्यान्त आवश्यकी अत्र संशयः नास्ति विज्ञानस्य अपि यदि अभिवर्धनाय किं भवति भाषायाः आवश्यकं भवति अन्यथा विज्ञानम् एकः विषयः भवति भाषा एकं माध्यमं भवति विषयं केन कया वयं प्रकाशयामः भाषाद्वारा एव प्रकाशयामः अतः विज्ञानवर्धनाय अपि भाषा आवश्यकी अस्ति व्यवहारज्ञानसम्पादनं यत्किमपि वयं व्यवहारे आचरामः तस्य ज्ञानं सम्पादनार्थम् अपि भाषा नित्यान्तम् आवश्यकं भवति एव अतः अत्र सम्यक् विकल्पः भवति उपरोक्तसर्वं भावग्रहणाय भाषा आवश्यकी अस्ति विज्ञान अभिवर्धनाय अपि भाषा आवश्यकी अस्ति व्यवहारज्ञानसम्पादनाय अपि भाषा आवश्यकी भवति अतः समुचितविकल्पः अत्र उपरोक्तसर्वम् इति भवति एव परवर्तिप्रश्नं पश्यन्तु ध्वन्यात्मकसचेतनतायाः आधिक्येन सम्बन्धः अस्ति ध्वन्यात्मकसचेतनतया सह अधिकाधिकस्य सम्पर्कः अस्ति श्रवणक्षमतायाः सह सम्भाषणक्षमतया सह पठनक्षमतया सह लेखनक्षमतया सह प्रश्नम् अवगच्छन्तु सामान्यरूपेण ध्वन्यात्मकसचेतन कुत्र सचेतन इत्युक्ते यत्र अशुद्धतां न भवति तत्रैव यदि कुत्रचित् अशुद्धं भवति चेत् तत्र यः सचेतनं करोति मार्गं प्रदर्शयति ध्वन्यात्मकसचेतनतायाः आधिक्यः कुत्र अधिकं भवति अत्र सम्यक् विकल्पः भवति पठनक्षमतया सह यदि पठनकौशलस्य विकासं भवति तर्हि अस्माकं ध्वन्यात्मकसचेतना अपि अधिकं वर्धनं भवति तत्र रूपेण भवति अतः तद् दृष्ट्वा वयं वदामः अतः तथा अशुद्धतां न भवति लेखने तु अत्र किं ध्वनिः एव न आगच्छति अतः अयं विकल्पः कदापि न भविष्यति सम्भाषणक्षेत्रे तु भवति किन्तु तद् चिरस्थायी न भवति अतः तत्रापि अधिकाधिकं वयं बलं दातुं न शक्नुमः भाषायाः क्षेत्रे श्रवणः अपि तत्र केवलं श्रवणं भवति अतः सचेतनं कर्तुं न पारयामः अतः अत्र समुचितविकल्पः भवति पठनक्षमतया सह ध्वन्यात्मकसचेतनतायाः अधिकसम्बन्धः भवति परवर्तिप्रश्नं पश्यन्तु मौनवाचनस्य उद्देश्यं किम् अस्ति वाचनगते वर्धनं वाचनस्य गते नियन्त्रणं प्राप्नुयुः शुद्ध उच्चारणस्य सम्पादने सहायताप्रदानं विरामादिचिह्नानां प्रयोगज्ञानं मौनवाचनस्य उद्देश्यं किम् अस्ति किमर्थम् अस्माकं मौनवाचनं कर्तुं छात्रान् वदामः ये केऽपि शिक्षाशास्त्रीं कुर्वन्ति ते प्रायः जानन्ति एव यदा पाठनसमाप्तेः पूर्वमेव गृहकार्यात् पूर्वमेव वयं मौनवाचनाय वदामः मौनवाचनस्य लक्ष्यं किम् अस्ति तत्र भवति सम्यक् विकल्पः वाचनगतेः वर्धनं छात्रा मौनवाचने किं भवति छात्रः मौनं भूत्वा एव एकमंशम् अथवा पाराग्राफ् केवलं पठन्ति एव अनेन तेषां वाचनगतेः वर्धनं भवति अन्यविकल्पान् पश्यन्तु वाचनस्य गते नियन्त्रणं प्राप्तुं कदापि न तत्र तु गतिमध्ये नियन्त्रणं प्राप्तुं मौनवाचनं कुर्मः चेत् न भवति यतोहि ते क्षिप्रगत्या पठन्ति मौनवाचनं कुरु इतोपि क्षिप्रगत्यां पठितुं ते शक्नुवन्ति शुद्ध उच्चारणस्य सम्पादने सहायताप्रदानं शुद्ध उच्चारणं यत्र भवति शुद्ध उच्चारणस्य सम्पादननिमित्तमपि सहायता करोति एव मौनरूपेण पठति अनेन शुद्ध उच्चारणस्य कुत्र अशुद्धतां करोति तद् ज्ञातुं न पारयामः
अतः अयं विकल्प अपि न भवति, यतो हि उच्चस्वरेण पठति चेदेव अस्माकं किं ज्ञातुं पारयम् कुत्र शुद्धम् अस्ति कुत्र अशुद्धम् अस्ति। विरामादिचिह्नानामपि प्रयोगज्ञानम् एतदपि ज्ञातुं न पारयम्, यतो हि स मौनः अस्ति, म्यूट् अस्ति, स विरामचिह्ने तिष्ठति अथवा न तिष्ठति अपि ज्ञातुं न पारयम्। अतः सम्यक् विकल्पः अत्र अस्ति, वाचनगते वर्धनाय एव मौनवाचनस्य आवश्यकता नित्यान्तं भवति एव। परवर्ती प्रश्नं पश्यामः, नोम चम्स्की जानन्ति प्रायः जनाः एव, विगतवर्षे अपि सी एच् टि 2021 मध्ये अपि अयं प्रश्नः आसीत्। नोम चम्स्की मतानुसारं भाषायाः कृते बालानां सहजातदक्षता अस्ति, अधिग्रहणस्य, अनुकरणस्य, रूपान्तरणस्य, अनुवादस्य एव। नोम चम्स्की महोदय भाषाविषये महान् वैज्ञानिकः अस्ति एव, पाश्चात्य वर्तते, तथापि नोम चम्स्की मतानुसारं भाषायाः कृते बालानां सहजातदक्षता अस्ति। सहजात इत्युक्ते अवगच्छन्तु जन्मजात इति। अत्र सम्यक् विकल्पः इति पश्यामः चेत् अधिग्रहणम् एव भवति। बालाः भाषां किं कुर्वन्ति, सहजात इत्युक्ते अधिग्रहणं कुर्वन्ति एव, यतोहि एतस्य श्रुत्वा एव सः अधिग्रहणं करोति, अनन्तरम् अधिगमः भवति। जन्मतः एव ते मातृगर्भात् एव भाषां श्रुत्वा स्मरणे स्थापयितुं शक्नुवन्ति, किन्तु व्यवहारे आनीतुं न शक्नुवन्ति। अतः तस्य मतानुसारं सहजातदक्षता अस्ति भाषायाः अधिग्रहणमेव। परवर्तिप्रश्नं पश्यन्तु, भाषाशिक्षणदृष्ट्या डेस् अवस्था श्रेष्ठा, भाषाशिक्षणदृष्ट्या निम्नलिखितेषु एव वदामि अहं का अवस्था श्रेष्ठा भवति। सम्यक् उत्तरम् अत्र पश्यामः चेत् अत्र भवति, पुस्तकस्य प्रयोगद्वारा भाषाशिक्षणदृष्ट्या श्रेष्ठा अवस्था भवति। पुस्तकानां प्रयोगं कृत्वा यदि पाठयामः चेत् उत्तमं भवति इति। पुस्तके एव बोधप्रश्नान् वयं स्वीकर्तुं शक्नुमः, काठिन्यनिवारणमपि पुस्तकद्वारा एव वयं कर्तुं शक्नुमः, कथानां श्रवणमेव अपि वयं यदि पुस्तके कथाः सन्ति चेत् ततः चित्वा एव वक्तुं शक्नुमः। अतः सम्यक् विकल्पः अत्र भवति पुस्तकस्य प्रयोगम् इति। भाषाशिक्षणदृष्ट्या पुस्तकस्य प्रयोगमेव अवस्था एव सर्व उत्कृष्टश्रेष्ठा पद्धतिः इति वक्तुं शक्नुमः एव। परवर्ती प्रश्नं पश्यन्तु, प्रारम्भिकबालान् शिक्षिका चित्राङ्कनं रङ्गकार्यं कर्तुं प्रोत्साहयति, एवं सा च नाम एवं करणस्य तस्य लक्ष्यं किम् अस्ति, कक्षायां निरवतां स्थापयितुं विद्यार्थिनः कार्यव्यवस्थां करोति। पश्यन्तु एतत् विकल्पः कदापि न भविष्यति, यतोहि छात्राः निरवतां भविष्यन्ति, कदा भविष्यन्ति निरवतः, यदा तेषां कृते वयं किमपि आदेशं दद्मः। अत्र छात्राः किं चित्राङ्कनं रङ्गकार्यं कुर्वन्ति, अत्र तु कोलाहलः अधिकः भविष्यति, अतः अयं विकल्पः न भवति एव। यतोहि छात्रान् किमपि कार्यं कर्तुं वयम् आदेशं दद्मः चेत् तत्र कोलाहलः भवति एव। परवर्तिविकल्पः अस्ति, सूक्ष्ममोटोर् कौशलस्य विकासं करोति, तेषां चिन्तनं यत्किमपि अस्ति यथा प्रोजेक्ट् वर्क् अस्ति, ते किं किं चिन्तयन्ति एतत् सर्वं ज्ञातुं सः करोति, अयं विकल्पः सम्यक् भवति एव। उद्यमानबालकलाकाराणाम् अवसरं ददाति, पश्यन्तु अयं विकल्पः अपि कदाचित् सम्भवति एव, अशुद्धम् इति न वदामि, तृतीयविकल्पः अपि भवति। सामान्यतया छात्रान् कार्यव्यस्तान् करोति, एतदपि अशुद्धं भवति, यतोहि छात्रान् कार्यव्यस्तं कर्तुं नाम चित्राङ्कनकार्यप्रदानं सम्यक् न भवति एव। अतः कदाचित् तृतीय अथवा द्वितीय भवति, ये सम्यक् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव सम्यक् उत्तरं किं भवति। अत्र समुचितविकल्पं भवति, सूक्ष्ममटरकौशलस्य विकासं करोति, अत्र सामान्यरूपेण वक्तुं शक्नुमः एव, तत्र अस्माकं लक्ष्यं भवति सूक्ष्ममटरकौशलस्य, छात्राणां मनसि यत् अस्ति तस्य चिन्तनस्य परिप्रकाशनं भवतु, तदेव अस्माकं ते अग्रिमदिवसे अपि एकः उत्तमः चित्रकारः भवन्तु, एतत् सर्वमेव अस्माकं तत्र लक्ष्यं भवति एव। परवर्तिप्रश्नं पश्यन्तु, नवदशप्रश्नः अस्ति, भाषाकौशलस्य विकासं करणीयं, विकासार्थं किं करणीयम् एव, पठनस्य विकासं करणीयम्, उच्चारणस्य विकासं करणीयं, लेखनस्य विकासं करणीयं, श्रवणस्य विकासं करणीयम्। अत्र भाषा नास्ति, भाषणम् इति कदाचित् भवति, भाषणकौशलविकासार्थं किं करणीयं, सम्यक् उत्तरमत्र भवति उच्चारणम् इति। सम्यक् उत्तरमत्र भवति उच्चारणम् इत्युक्ते भाषणकौशलस्य अथवा भाषाकौशलस्य विकासार्थं वयं किं कुर्मः, उच्चारणे यदि ध्यानं दद्मः तर्हि अस्माकं ज्ञानवर्धनं भवति एव। चाणक्यस्यपि एकं वाक्यं प्रसिद्धम् अस्ति, विद्या भाषणं मुखं प्रमाणम् इति। इत्युक्ते ज्ञानं तस्य मुखे कियत् अस्ति, केन ज्ञातुं शक्नोमि, यदि तस्य मुखे भाषणम् अस्ति, स यदि मुखेन वक्तुं शक्नोति तर्हि वयं ज्ञातुं पारयामः स विद्वान् अस्ति अथवा नास्ति। परवर्तिप्रश्नं पश्यन्तु, विंशतिप्रश्नः अस्ति, भाषाकौशलानाम् अध्यापनं भवेत् अनुकरणमाध्यमेन पृथक्तया विस्तृतविवरणेन सामग्रिकरूपेण। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति, भाषाकौशलानाम् अध्यापनं कथं भवति इति। सम्यक् विकल्पः अत्र भवति,
समग्रिकरूपेण एव समग्रिकरूपेण इत्युक्ते तत्र ये अस्माकं चत्वारि कौशलानि सन्ति श्रवणं भाषणं पठनं लेखनम् एवं प्रकारेण यत् कौशलानि सन्ति समग्रिकरूपेण यदि चालयामः चेत् तेन अस्माकं भाषाविकासः सम्यक्तया भवति एव अतः सम्यक् विकल्पत्र भवति सामग्रिकरूपेण इति परवर्तिप्रश्नं पश्यन्तु एकविंशति प्रश्नः अस्ति बालकेषु सिद्धान्तः सर्वाधिकः भवति नाम इत्युक्ते अधोस्तनेषु कः सिद्धान्तः बालानां कृते अत्यन्त उपयोगी भवति अभ्यासस्य सिद्धान्तः रुचेः सिद्धान्तः स्वाभाविकतया सिद्धान्तः प्रवृतेः सिद्धान्तः इति अत्र समुचितविकल्पः भवति बालकेषु स्वाभाविकतया सिद्धान्तः एव सर्वाधिकमहत्त्वपूर्णं भवति परवर्तिप्रश्नः अस्ति मौखिकभाषाकौशलस्य विकासार्थं निम्नलिखितेषु कः प्रयोगः सर्वाधिक उपयोगी भविष्यति मौखिकभाषाकौशलस्य विकासम् इति प्रश्नः अस्ति पठनम् एकलं सामूहिकं च नाट्य अभिनयेन सहभागः शिक्षकस्य पाठनात् अनन्तरं पाठ्यपुस्तकस्य एकस्य पाठस्य सामूहिकरूपेण पठनं शिक्षकस्य अनु सामूहिकरूपेण शब्दानां शुद्ध उच्चारणस्य समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव अत्र मौखिकभाषाकौशलस्य विकासार्थं कः अत्यन्त उपयोगी भवति एव अत्र समीचीनविकल्पः भवति नाट्य अभिनयेन सहभागः यदि कस्यचित् कृते वयं वदामः नाट्यं करोतु अभिनयं करोतु अभिनयमध्ये किं भवति स नूतनं नूतनं वाक्यं चिन्तयति वाक्यानपि स स्मरणे स्थापयति अनेन वयं मौखिकभाषाविकासं नाम मौखिकभाषाकौशलस्य मूल्याङ्कनं कर्तुं शक्नुमः स कियत् शुद्धरूपेण वक्तुं पारयति तस्य भाषाशुद्धता कियत् अस्ति एतेषु विषयेषु वयं ज्ञातुं पारयामः एव समुचितविकल्पत्र नाट्य अभिनयेन इति भवति एव परवर्तिप्रश्नः अस्ति छात्रः कस्मिन् सिद्धान्ते सक्रियः भवति अत्र चत्वारः सिद्धान्ताः सन्ति एतेषु कस्मिन् सिद्धान्ते छात्रः अत्यन्तसक्रियः भवति पश्यामः चेत् अत्र सम्यक् विकल्पः भवति क्रियाशीलतायाः सिद्धान्तः छात्रः यदि वयं प्रोजेक्ट् वर्क् इत्यादिकं दद्मः क्रियाकलापाः यदि दद्मः तेषां कृते तेन छात्रः किं भवति अत्यधिकसक्रियः भवति सः कार्यं कर्तुम् इतोपि सः इच्छति अतः सम्यक् विकल्पः अत्र भवति क्रियाशीलतायाः सिद्धान्तः इति अधिकाधिक प्रोजेक्ट् दद्मः चेत् छात्रः किम् अधिकं रुचिं प्रदर्शयति एव सः अधिकं सक्रियं भवति एतत् मम करणीयम् अस्ति एवं धिया सः अधिकं कार्यमपि करोति अतः सम्यक् विकल्पः अत्र क्रियाशीलतायाः सिद्धान्तः इति भवति एव परवर्तिप्रश्नं पश्यन्तु द्वितीयकक्षायाः शिक्षिका कक्षास्थितवस्तूनि लिखितशब्दानां नामानि कृतवती एतेन छात्राणां कृतवस्तुभिः सह सम्बन्धस्थापने सहायतां भविष्यति एवंविधं कार्यं छात्राणां सम्बन्धनं करिष्यति व्याकरणज्ञानस्य लेखनकौशलस्य शब्दज्ञानस्य हस्ताक्षरस्य समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव अत्र सम्यक् विकल्पः अस्ति शब्दज्ञानस्य पश्यन्तु एकं चित्रं सः स्थापयति गजः तत्र एकं चित्रं स्थापयति पुनश्च म इति वर्णस्य विषये पाठनीयमस्ति मुनिः एवं प्रकारेण प इति अस्ति पुस्तकम् अनेन तस्य प्रत्येकवस्तुभिः सह तत्र परिचयं कारयति एतद् लक्ष्यं किम् अस्ति शब्दानां विषये इतोपि तस्य ज्ञानवर्धनं भवतु इति तस्य मुख्यं लक्ष्यमस्ति परवर्तिप्रश्नं पश्यन्तु संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यो अस्ति संस्कृतशिक्षादानस्य मुख्यम् उद्देश्यं किम् अस्ति रक्षात्मकं ज्ञानात्मकं सृजनात्मकम् उपयुक्त सर्वे अत्र समुचितविकल्पं यदि पश्यामः अत्र समुचितविकल्पः भवति उपयुक्त सर्वे इति संस्कृतशिक्षाप्रदानस्य प्रमुखम् उद्देश्यम् अस्माकं भवति उपयुक्त सर्वे अत्र रक्षात्मकः भवेत् स्वस्य आत्माविलम्बी भवेत् छात्रः ज्ञानात्मकः अपि तस्य ज्ञानवर्धनमपि भवेत् पुनश्च रचनाकौशलम् अपि तस्य दक्षतावर्धनं भवेत् एतत् अस्माकं लक्ष्यं भवति अतः सम्यक् विकल्पः अत्र भवति उपयुक्त सर्वे इति परवर्तिप्रश्नः अस्ति यथा पाठे निर्दिष्टं तथा कथयः घटनाक्रमं योजयित्वा तृतीयकक्षया शिक्षिका छात्रान् निर्दिशति एषा कार्यकलापः साहाय्यं करिष्यति पठनावबोधे बोधनीयप्रविष्टे बालानां लेखनकौशलस्य विकासे बालानां वार्तालापसमयस्य सीमावर्धनं नाम अत्र भवन्तः द्रष्टुमर्हन्ति एव अत्र किं वदति एकं निर्दिष्टं तथा कथाम् अथवा घटनां योजयित्वा शिक्षिका एकं छात्राणां पुरतः स्थापयति इदानीं छात्रान् सः किं निर्दिशति एकं कार्यकलापनिमित्तं सः वदति एव आदेशं ददाति एतत् तत्र कस्य लक्ष्यमस्ति एव पठन अभवोदे छात्रः कियत् पठितवन्तः तस्य मूल्याङ्कनार्थं नाम शिक्षिका एवं करोति एव वर्तमानसमये संस्कृतपरीक्षा आयोजिता भवति वस्तुनिष्ठरूपे मौखिकरूपे निबन्धात्मकरूपे सर्वे यदि पश्यामः चेत् अत्र समुचितविकल्पः भवति
सर्वेव यतो हि वस्तुनिष्ठ परीक्षा द्वारा अपि छात्राणां मूल्यांकनं भवति वार्षिक परीक्षा आदि अथवा फॉर्मेटिव सम्मेटिव एवं प्रकारेण अपि भवति तत्रापि वस्तुनिष्ठ परीक्षा नाम प्रश्नाः भवन्ति मौखिक रूपेण अपि कुर्वन्ति केषुचित् स्थानेषु श्लोकानां गानम् इत्यादि अपि चलति निबंध रूपेण भवति अतः सम्यक् विकल्पत्र सर्वे इति भवति एव परवर्ती प्रश्न अस्ति अधोलिखितेषु किं बालानां भाषा दक्षतायाः आकलने न्यूनं प्रभावकारी भवेत् छात्राणां भाषा दक्षतायाः आकलनार्थं सर्वाधिक न्यूनम् इत्युक्ते अत्यधिक न्यूनं प्रभावकारी भवति एव प्रश्नम् एकवारं पश्यन्तु एव भाषा दक्षतायाः आकलनं यदा कुर्वन्ति तस्मिन् समये न्यूनं प्रभावकारी भवति न्यूनं पुनश्च न्यूनं मध्ये बहु प्रभेदः अस्ति पश्यन्तु न्यूनम् इत्युक्ते अत्यन्तं न्यूनं भवति एतेषु कः भाषाशिक्षणे अत्यन्तं न्यूनं प्रभावकारी भवति कथाकथनं कथालेखनं मृतवर्णनं श्रुतलेखनं समुचितविकल्पं पश्यन्तु समुचितविकल्पः भवति श्रुतलेखनम् इति श्रुतलेखनक्षेत्रे एव बालानां निश्चितरूपेण प्रभावकारी एव भवति यतो हि श्रुतलेखनद्वारा कः कस्य कियत् ज्ञानम् अस्ति ज्ञातुं न पारयम् कस्य व्याकरणगत ज्ञानं कियत् अस्ति ज्ञातुं न पारयम् यदि कथाकथनं कुर्मः कथा स्वयं कथा विचित्य लेखन्तु इति वदामः अथवा वृत्तलेखनाय आदेशं दद्मः चेत् वयम् आकलनं कर्तुं शक्नुमः कस्य कियत् ज्ञानम् अस्ति श्रुतलेखने केवलं हस्ताक्षरस्य एव अभ्यासं भवति तस्य कर्णं सः कियत् श्रुत्वा स्मरणे संस्थापयितुम् अर्हति तदेव ज्ञातुं पारयामः न तु अन्यं किमपि परवर्तिबिन्दुः अस्ति मूल्याङ्कनस्य प्रमाणीकृतविधिः अस्ति मूल्याङ्कनस्य प्रमाणीकृतविधिका अस्ति बुद्धिपरीक्षणं प्रश्नावली आत्मकथा व्याख्या यदि पश्यामः चेत् तत्र समुचित उत्तरं भवति एव मूल्याङ्कनस्य प्रमाणीकृतः विधिः भवति बुद्धिपरीक्षणम् इति परवर्तिप्रश्नं पश्यन्तु अधस्तनेषु निर्देशेषु छात्राणां भाषा क्षमताविकासार्थं किं सर्वाधिकम् उपयोगी भवति छात्राणां भाषाविकासार्थं सर्वाधिकम् उपयोगी का भवति भवतः प्रियपुस्तकेषु एकतमस्य नाम वदतु रोचते इति पदं प्रयुज्य एकं वाक्यं निर्मातु भवता भवत्याः मातुः मध्ये एकः संवादः एव स्थापयतु पुनश्च स्वपाठ पठितकवितायाः कवेः नाम लिखतु इति पश्यामः चेत् अत्र समुचितविकल्पः भवति नाम प्रश्नमस्ति छात्राणाम् अथवा भाषाविकास अथवा क्षमताविकासः कियत् अभवत् इति ज्ञातुम् अत्र समुचितविकल्पः भवति एव भवतः पुनश्च भवतः मातुः मध्ये एकः संवादः एव लिखतु एव अनेन स्वयमेव छात्रः विचिन्त्य किमपि लिखति येन वयं तस्य भाषाकौशलस्य ज्ञानं प्राप्तुं शक्नुमः एव मित्राणि एते एव अद्यतन केचन प्रश्नाः आसन् आगामिदिनतः वयं 50 प्रश्नानाम् अभ्यासं कुर्मः तावत्पर्यन्तं विरमामि जयतु भारतं वदतु संस्कृतं वन्दे मातरं धन्यवादः मित्र नमस्कारः मित्राणि शुभसन्ध्या कॉन्ट्रैक्ट हाई स्कूल टीचर 20 द्वाविंशति निमित्तं